अस्मत्परमगुरुभ्यो नमः। ओम अस्मत्परमेष्ठिगुरुभ्यो नमः। ओम अस्मत्सर्वगुरुभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्यद्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं पुष्वक्सेनं तमाश्रये। हरिः ओम तत्सत्। श्री गोविंद गोविंद गोविंद। अस्य श्री भगवतः महापुरुषस्य विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्री शोभकृन्नाम संवत्सरे दक्षिणायने हेमंत ऋतौ मार्गशीर्षमासे कृष्णपक्षे एकादश्यां शुभतिथौ भानुवासरयुक्तायां विशाखा नक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायां अस्यां एकादश्यां शुभतिथौ श्री भगवतः श्री वासुदेवस्य दिव्याज्ञया श्री वासुदेव प्रीत्यर्थम अस्य देवदेवस्य भगवतो वासुदेवस्य श्री भूमिनीला गोदा पद्मावती नायिका समेत श्री श्रीनिवास स्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्री पद्मावती नायक्याः प्रीत्यर्थम राजराष्ट्राभिवृद्ध्यर्थम लोकक्षेमार्थम वैवाहिक महोत्सव कर्मणि कल्याणोत्सवानिकि समर्पिंచుకున్న ఉభయదాతలు మీ గోత్రం పేరు నక్షత్రం మీ శ్రీమతి యొక్క పేరు నక్షత్రం పిల్లల యొక్క పేరు నక్షత్రం రాశిని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. क्षेमस्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्यानाम् अभिवृद्ध्यर्थम धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम राजद्वारे सर्वकार्यानुकूल सिद्ध्यर्थम अरोग दृढगात्र वज्र शरीरता सिद्ध्यर्थम श्री पद्मावती नायिका समेत श्रीनिवास स्वामी परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम श्रीपांचरात्र भगवच्छास्त्रोक्त विधानेन कल्याण महोत्सवम् आचार्य मुखेन करिष्ये। श्री पद्मावती प्रीयतां प्रीयतां भगवती पद्मावती। मंगलवाद्यम्।
पोतास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने कृत्वा कृतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्य अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु उपजग्स्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पजसा पयोभिः ऋतावरी यज्ञिजयमा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संहृतगं रसं सत्त्वगं सपूतमश्नाते सुदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संहृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सत्पिर्मधूदकं पावमाने स्वस्त्यजनेः सुदुघाहि पयस्वतीः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्यजनेः सुदुघाहि घृतश्रुतः ऋषिभिः संहृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातो सोमस्वस्य वरुणः समीक्ष्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवस्सुवः तच्छन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे एषं चतुष्पदे ॐ शान्तिः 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 ॐ भद्रं दधातु ॐ शान्तिः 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 भद्रं कर्णेभिष्णुनुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः इषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करर्धिया वायुवश्वारश्मिपतयः परि इच्छात्मानो अद्रुहः देवीर्भुवनसोवरीः पुत्रवत्वाय मे सुता महानान्यैर्महामानाः महसो महसस्वः देवीः पर्जन्यसोवरीः पुत्रवत्वाय मे सुता अपाश्नुष्टिमपारक्षः अपाश्नुष्टिमपारघम् अपा अघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजीतागिष्टा भुवनं देवसोवरीः आदित्यानदितिं देवीम् योनिनोर्ध्वमुदीशत शिवा नश्यन्तमा भवन्तु दिव्या आप औषधयः समृडीका सरस्वती माते व्योमसन्दृशी स्मृतिः प्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विधा अस्यते सूर्यो मरीचिमा दत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण स्मृतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्या अत्स्यन्दते यथा तान्नद्योऽभिसमायन्ति सोरुस्सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरग्निश्रिताः अनुषष्टमहषष्ट सर्वे समपयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुस्सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अणुभिष्टमहद्भिष्ट समारूढः प्रदृश्यते संवत्सरः प्रत्यक्षेण नाधिसत्वः प्रदृश्यते पटरो विक्लिधः पिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगं हि शिरो नानामुखे कृत्स्नं तदृतुलक्षणम् उभयतः सप्ते इन्द्रियाणि जल्पितं त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्य जतन्ते अन्यत् इषुरूपे अहनेद्यौरिवासि विश्वाहि माया अवसि स्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव
यक्षेण प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमगं रूपं योऽस्य महानर्थ उत्पत्स्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात् सा कञ्जानागुं सप्तथमाहुरेकजं षडुद्यमा ऋषयो देवजा इति तेषामिष्टानि विहितानि धामशः स्थात्रे रेजन्ते विकृतानि रूपशः कौनुमर्या अमिथितः सखा सखायमब्रवीत् जहाको अस्मदीशते यस्तित्याज सखिविदगं सखायं न तस्य वाच्यपि भागो अस्ति यदीगं शृणोत्यलकगं शृणोति न हि प्रवेद सुकृतस्य पन्थामिति ऋतुरुतुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगंशका वल्गाः शुक्लकृष्णौ च षाष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमूनादयतेत्यन्यान् अमोघश्च परिरक्षतः एतावाचः प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेवविजानीयात् प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूना अन्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगं सर्वां ज्योतिषा अप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्याना अन्निबोधत संवत्सरीनं कर्मफलं वर्षाभिर्ददतागुंसः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन अव्यथयन्निव रुरुदक्ष इव दृश्यते ह्लादयते यज्ज्वलतश्चैव शाम्यतश्चास्य चक्षुषी या वै प्रजाभ्रग्गृह्यन्ते संवत्सरात्ताभ्रग्गृह्यन्ते याः प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोत्थितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्गनन्नास्ति बभूना अन्तन्निबोधत कनकाभानि वासागुंसि अहतानि निबोधत अन्नमश्नीतवर्ज्मीत अहम्बो जीवनप्रदः एतावाचः प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधून्वन्तोऽभिघ्नन्त इव वातवन्तो मरुद्गणाः अमुचो अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेः अपद्भस्तैर्वस्तिवर्णैरिव विशिखासः कपर्दिनः अक्रुद्धस्य योत्स्यमानस्य क्रुद्धस्य बलोहिनी हेमतश्चक्षुषी विद्यात् अक्ष्णयो ओह क्षिपनोरिव दुर्भिक्षन् देवलोकेषु मनूनामुदकं गृहे एतावाचः प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निः पवमाना अन्वै ईक्षता इह जीविकामपरिपश्यन् तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्म सप्रथा आवृणे अतिताम्राणि वासागुंसि अष्टिवज्रिशतघ्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृक्कच्छ न विद्यते दिव्यस्यैका धनुरार्तिः पृथिव्यामपराश्रिता पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्यामच्छिनत्स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव शक्यो रुद्रस्यत्वेव धनुराग्निः शिर उत्पिपेष सप्रवर्ग्यो भवत् तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य स शिरः प्रतिदधाति नैनगं रुद्र आरुको भवति य एवं वेद अत्यूर्ध्वाक्षोतिरश्चात् शिशिरः प्रदृश्यते नैव रूपन्न वासागुंसि न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हि ग्रस्रातः सतस्तद्देवलक्षणं लोहितोक्ष्णिशारशीर्ष्णिः सूर्यस्योदयनं प्रति वङ्करोषिण्यञ्जलिकां वङ्करोषि निजानुकामेऽन्यञ्जलिका अमीवाचमुपासतामिति तस्मै सर्वर्तवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद स खलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुंशुमतीमतिष्ठत् या न कृष्णो दशभिः सहस्रैः तावर्तमिन्द्रश्च्याधमन्तम् उपस्तुहितं नृमनामसद्रामिति एतयैवेन्द्रः सह असुरान् परिवृश्यति पृथिव्यगुंशुमती तामन्वस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्या अन्ते वासिनौ योऽन्यस्मै इद्रुह्यातां यो दृश्यति भ्रश्यते स्वर्गाल्लोकात् इत्युर्तुमण्डलानि सूर्यमण्डला अन्याख्यायिकाः
अत ऊर्ध्वं सनिर्वचनाः आरोगो भ्राजः पटरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मे सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावत् इन्द्रियावत् पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानवधिविष्णये ममिति ते अस्मे सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रष्टा कर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वाध्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नो कश्यप इति उभौ वेदयिते न हि शेकुमिव महामेरुं गन्तुम् अपश्यमहमेतत्सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गा निहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पथिभिर्दक्षिणावान् ते अस्मे सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तर्द्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोतारऋत्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतु उन्करोति एतजैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति यद्याव इन्द्रते शतगं शतं भूमिः उत स्युः तत्त्वा वज्रेन् सहस्रगं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्चेति वेदमभ्रन्निविशते वायगं संवत्सरो मिथः वाहक्वेजं देवरात्रि पमासा ऋतवश्चिताः अर्धमासा मुहूर्ताः निमेषास्त्रुटिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्रा अन्यपः प्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमि इयञ्चासौ चरोदसी किग्युस्विदत्रान्तरा भूतं येने मे विधृते उभे विष्णुना विधृते भूमि इति वत्सस्य वेदना इरावती धेनुमतिः भूतं सूयवसिनी मनुषे दशस्ये यष्टब्धाद्रोदसी विष्णवेते दाधर्थ पृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्धारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्धारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वापरं मृत्युम् अवमं मध्यमं च तुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति अमुमाहुः परं मृत्युम् पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युम् पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्था ततो गृहान् कश्यपादुदिताः सूर्याः पापान्निर्घन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः ते शरीराः प्रपद्यन्ते यथा पुण्यस्य कर्मणः अपा अन्यपादकेशासः तत्र ते यो निजाजनाः कृत्वा पुनर्मृत्युमापद्यन्ते पद्यमानाः स्वकर्मभिः आशादिकाः कृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद सकल्वैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति कश्यपस्यातिथिः सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिरः दीर्घश्रुतमः इन्द्रस्य घर्मो अतिथिरिति कश्यपः पश्यको भवति
यत्सर्वं परिपश्यतीति सौक्ष्म्यात् अथाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेन च सुपथा राजे अस्मान् विश्वानि देव वयुनानि विद्वान् युयोध्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नम उक्तिं विधेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पंक्तिराधाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्टौ वसवः क्षिता इति यथर्त्वेवाग्नेरर्चिर्वर्णविशेषाः नीलार्चिश्च पीतकार्चिश्चेति अथवा योरेकादश पुरुषस्यैकादश स्त्रीकस्य प्रभ्राजमानाप्यवदाताः याश्च वासुकि वैद्युताः रजताः परुषाः श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद सहोवाच व्यासः पाराशर्यः विद्युद्वधमेवाहं मृत्युमयि इच्छमिति तत्त्वकामगं हन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राट् अङ्घारिर्बम्भारिः हस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान्सु उर्यवर्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमेऽप्योमन्निति वाचो विशेषणम् अथ निगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः श्वापयो गृहमेधा अष्टेत्येते ये चेमेषिमि विद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमूल्लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्या जिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावत शिवानः प्रदिशो दिशः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे सोमपात् असोमपात् इति निगतव्याख्याताः सहस्रवृदियं भूमिः परं व्योम सहस्रवृत् अश्विना भुज्यूना सत्या विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योम मिथुनन्ता अतुर्यथुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यत् विषुरूपे अहनीद्यौरिवस्थः विश्वाहि माया अवथस्वधावन्तौ भद्रा वा आं पूषणा विहरातिरस्तु वासा अत्यौ चित्रौ जगतो निधानौ द्यावा भूमि चरथः सगुं सखायौ तावश्विना रासभा आश्वाहवं मे शुभस्पति आगतगुं सूर्यया सह त्युग्रोह भुज्यमश्विनोदमेघे रयिन्न कश्चिन्ममृवा अवाहाः तमोहथुर्नवभिरा आत्मन्वतीभिः अन्तरिक्षप्रुड्भिरपोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्या भुज्यमोहथुः पतङ्गैः समुद्रस्य धन्वन्नार्द्रस्य पारे त्रिभिरथैः शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नाति शाम्बरः आपपूरुषम्बरश्चैव सवितारे पसो भवत् त्यगं सुतृप्तं विदित्वैव बहुसोमगिरं वशी अन्वेति तुग्रोवक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽद्योत्योतः वाचोगाः पिपाति तत् स तद्गोभिस्तवा अत्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः
एवमेतौ स्थो अश्विना ते एतेद्युः पृथिव्योः अहरहर्गर्भं दधाथे तयोरेतौ वत्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अह्नोऽग्निः ताम्रो अरुणः ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अभिसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगं रात्रि गर्भिणी पुत्रेण संवसति सेयगं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणम् यद्रात्रौ रश्मयः यथा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणम् प्रजयिष्णुः प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यः पुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतम् महः समुद्रं वरुणस्तिरो दधे धीरा इच्छे कुर्धरुणेश्वारभम् पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नत दामो अश्नुते श्रुता स इद्वहन्तस्तत्समाशत ब्रह्मा देवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यत् सर्वे त्रयो अगस्त्यश्च नक्षत्रैः शङ्कृतो वसन् अथ सवितुष्यावाश्वस्य वर्तिकामस्य अमीयऋक्षा निहिता स उच्चा नक्तन्ददृष्टे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकषच्चन्द्रमा नक्षत्रमेति तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगं सर्वधातमं तुरम्भगस्य धीमहि अपागूहत सविता त्रिभीन् सर्वा अन्दिवो अन्धसः नक्तन्तान्यभवन् दृशे अस्थियस्थना सम्भविष्यामः नाम नामैव नाम मे न पुंसकं पुमागस्त्र्यस्मि स्थावरोऽस्म्यथ जङ्गमः यजे यक्षियष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्ध्योऽस्म्यहं विभुः स्त्रियः सतीः ता उमे पुगुंस आहुः पश्य दक्षण्वान् न विचेतदन्धः कविर्यः पुत्रः स इमाचिकेत यस्ता विजानात् सवितुः पिता सत् अन्धो मणिमविन्दत् तमनङ्गुलिरावयत् अग्रीवः प्रत्यमुञ्चत् तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्षाखम् वृक्षं यो वेद सम्प्रति न स जातु जनश्रद्दध्यात् मृत्युर्मामारयादितिः हसितगं रुदितं गीतं वीणापणबलासितं मृतं जीवं च यत्किञ्चित् अंगानि स्नेव विद्धि तत् अतृष्यग्स्तृष्यध्यायत् अस्माज्जाता मे मिथोचरन् पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्दत् सोऽनङ्गुलिरावयत् सोऽग्रीवः प्रत्यमुञ्चत् सोऽजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेत् यदि प्रविशेत् मिथोचरित्वा प्रविशेत् तत्सम्भवस्य व्रतम् आतमग्ने रथं तिष्ठा एकाश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति न व्यथते नास्याच्छो यातु सज्जति यच्छ्वेता अन्रोहितागिश्चाग्नेः रथे युक्त्वाधितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्टये विगुंशत्या च तिसृभिश्च वहसे त्रिगुंशता च नियुद्भिर्वायविहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानां गर्भमाधेहि यः पुमान् इतः सिक्तगं सूर्यगतं चन्द्रमसे रसङ्कृधि वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधता आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वाके चिन्निये मुरिन्न पाशिनः दधन्वे बताइः मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामाके चिन्निये मुरिन्न पाशिनः निधन्वे बताम् इमि अणुभिश्च महद्भिश्च
निघृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुक् अग्निर्बिभ्राष्टिवसनः वायुश्वेतसिकद्रुकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषनश्वस्य मेने गौरावस्कन्दिन्नहल्यायै जार कौशिकब्राह्मणगौतमब्रुवाण अरुणाश्वा इहागताः वसवः पृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्राश्वास्ताम्ररथाः ताम्रवर्णास्तथासिताः दण्डहस्ताः खादद्गतः इतो रुद्राः पराङ्गताः उक्तग्रस्थानं प्रमाणं च पुरयित बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रथेनोदकवर्त्मना अप्सुषा इति तद्वयोः उक्तो वेषो वासागुंसि च कालावयवानामितः प्रतीच्या वासात्या इत्यश्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रौहिणो मीमागुंसाञ्चक्रे तस्यैषा भवति वाश्रेव विद्युदिति ब्रह्मण उदर नमसि ब्रह्मण उदीर नमसि ब्रह्मण आस्तर नमसि ब्रह्मण उपस्तर नमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरघाहरत् अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरघाहरत् अष्टयोनीमष्टपुत्राम् अष्टपत्नीममून्दिवम् अहं वेद न मे मृत्युः न च मृत्युरघाहरत् सुत्रामानं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परि देवा उपप्रैत् सप्तभिः परामार्ताण्डमास्यत् सप्तभिः पुत्रैरदितिः उपप्रैत् पूर्व्यं युगम् प्रजायै मृत्यवेतत् परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगंशश्च भगश्च इन्द्रश्च विवस्वागश्चेत्येते हिरण्यगर्भो हगुंसः शुचिषत् ब्रह्मजज्ञानन्तदित्पदमिति गर्भः प्राजापत्यः अथ पुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापशूनां मामम प्राणानादायोदगाः असव्योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापशूनां मामम प्राणानादायास्तङ्गाः असौय आपूर्यते स सर्वेषां भूतानां प्राणैरापूर्यते मामे प्रजायामापशूनां मामम प्राणैरापूरिष्ठाः असव्योपक्षीयते स सर्वेषां भूतानां प्राणैरपक्षीयते मामे प्रजायामापशूनां मामम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपतमोत्सृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपतमोत्सृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति चोत्सर्पन्ति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपतमोत्सृपत अयगं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपमोत्सृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपमोत्सृप इयगं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति चोत्सर्पति च मामे प्रजायामापशूनां मामम प्राणैरपप्रसृपमोत्सृप ॐ भूर्भुवस्वः एतद्वो मिथुनं मानो मिथुनगं रेड्वम् अथादित्यस्याष्टपुरुषस्य वसूनामादित्यानागस्थाने
ಶ್ರೀ ಪದ್ಮಾವತಿಯೇ ನಮಃ. ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವದ ಭಾಗವಾಗಿ ನಡೆಯುತ್ತಿರುವ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಆ ಜಗನ್ಮಾತೆಯ ದಿವ್ಯವಾದಂತಹ ವೈಭವವನ್ನು ವರ್ಣಿಸುತ್ತಾ ಇದಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ಅನೇಕ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅರ್ಚಕರು ನಿರ್ವಹಿಸುತ್ತಾರೆ. ಈ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ತಾವಿದೀಗ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಕನ್ಯಾದಾನದ ನಂತರ ನಡೆಸುವಂತಹ ಪ್ರಕ್ರಿಯೆ ಇದಾಗಿದೆ. ಕನ್ಯಾದಾನದ ಭಾಗವಾಗಿ ಪರಮಾತ್ಮನಿಗೆ ಆ ಜಗನ್ಮಾತೆಯನ್ನು ಅರ್ಪಿಸುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸಿ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಎನ್ನುವಂತಹ ಪ್ರಕ್ರಿಯೆಯನ್ನು ಇದೀಗ ನಿರ್ವಹಿಸುತ್ತಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತಿದ್ದೀರಿ. ಆ ಜಗನ್ಮಾತೆಯ ದಿವ್ಯವಾದಂತಹ ಕಂಠವನ್ನು ಅಲಂಕರಿಸಲಿಕ್ಕಿರುವಂತಹ ಮಾಂಗಲ್ಯ ಇದಾಗಿದೆ. ಪರಮಪುರುಷನಾಗಿರುವಂತಹ ಪರಮಾತ್ಮನ ಕರಕಮಲಗಳಿಂದ ಬಂಧಿಸಲ್ಪಡುವ ಅಭಿಮಂತ್ರಿಸಲ್ಪಡುವಂತಹ ಈ ಮಾಂಗಲ್ಯ ಸಕಲ ಲೋಕಗಳಿಗೂ ಶುಭವನ್ನು ಉಂಟು ಮಾಡುತ್ತದೆ. ಅಂತಹ ಶುಭಕರವಾದಂಥ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ತಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಆ ಮಾಂಗಲ್ಯವನ್ನು ಪೂಜಿಸುವಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ಮಂಗಲ ದೇವತೆಯನ್ನು ಆಹ್ವಾನಿಸುವುದರಿಂದಾಗಿ ಆ ದೇವತೆಗೆ ಅರ್ಘ್ಯಪಾದ್ಯ ಆಚಮನೀಯ ಅಲಂಕಾರ ವಸ್ತ್ರಾದಿ ಸಕಲ ಉಪಚಾರಗಳನ್ನು ಕೂಡ ಈ ಸಂದರ್ಭದಲ್ಲಿ ನಿರ್ವಹಿಸಲಾಗುತ್ತದೆ. ಅದೇ ರೀತಿಯಲ್ಲಿ ಆವಾಹಿತ ದೇವತೆಗೆ ಮಾಡಬೇಕಾದಂತಹ ಎಲ್ಲ ಉಪಚಾರಗಳನ್ನು ನಿವೇದಿಸುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯ ಭಾಗವಾಗಿ ವಿವಿಧ ರೀತಿಯ ಪುಷ್ಪಗಳಿಂದ ಅನೇಕ ವಿಧವಾದ ಮಂಗಲ ದ್ರವ್ಯಗಳಿಂದ ಅಂತಹ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸಿದ್ದಾರೆ. ಈ ಶುಭಕರವಾದಂತಹ ಒಂದು ಸಂದರ್ಭದಲ್ಲಿ ಈ ಒಂದು ಧಾರೆ ಎರೆದು ಕೊಡುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆ ಅದನ್ನು ನಿರ್ವಹಿಸುವಂತಹ ಭಾಗವಾಗಿ ಪರಮಾತ್ಮನ ಕರಕಮಲಕ್ಕೂ ಆ ಜಗನ್ಮಾತೆಯ ಕರಕಮಲಕ್ಕೂ ಮಧ್ಯದಲ್ಲಿ ಒಂದು ಮಾಲಿಕೆಯನ್ನು ಇರಿಸಿರುವುದನ್ನು ತಾವು ಗಮನಿಸುತ್ತೀರಿ. ಇದು ಅವರಿಬ್ಬರ ಮಧ್ಯದಲ್ಲಿ ಒಂದು ಬಂಧವನ್ನು ಏರ್ಪಡಿಸುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆ. ಅದಕ್ಕನುಗುಣವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ಈ ಜಲಧಾರೆಯನ್ನು ನಿರ್ವಹಿಸುವುದರ ಮೂಲಕ ಈ ಒಂದು ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ಪೂರ್ಣಗೊಳಿಸುತ್ತಿದ್ದಾರೆ. ಇದು ವಿವಾಹಗಳಲ್ಲಿ ಧಾರೆ ಎರೆಯುವಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯ ಪ್ರತೀಕಭೂತವಾದದ್ದು. ಅದಕ್ಕನುಗುಣವಾದಂತಹ ರೀತಿಯಲ್ಲಿ ಪ್ರಕ್ರಿಯೆಯನ್ನು ನಿರ್ವಹಿಸಿ ಇದೀಗ ಮಂಗಳಾಷ್ಟಕಗಳನ್ನು ಹಾಡಲಾಗುತ್ತಿದೆ. ವಧುವರರ ವೈಭವವನ್ನು ತಿಳಿಯಪಡಿಸುವಂತಹದ್ದೇ ಮಂಗಳಾಷ್ಟಕ. ಅದರಲ್ಲಿ ಆ ಜಗನ್ಮಾತೆಯ ವೈಭವವನ್ನು ಪರಮಪುರುಷನಾಗಿರುವಂತಹ ಪರಮಾತ್ಮನ ಶ್ರೇಷ್ಠತೆಯನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ವರ್ಣಿಸಿ ಹೇಳಲಾಗುತ್ತದೆ. ಇದೀಗ ಮಾಂಗಲ್ಯ ಧಾರಣೆಯ ಮುಹೂರ್ತ ಸನ್ನಿಹಿತವಾಗಿದೆ. ಮಂಗಳವಾದ್ಯ ಪುರಸ್ಸರವಾಗಿ ಮಾಂಗಲ್ಯ ಧಾರಣೆ.
ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీవేళ అట్టే లక్ష్మీనారాయణ యోగము అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పశ్చాదేవ ప్రతిష్టతి వహంతీర్గృహ్ణాతి తా ఉత్తరత ఉపదధాతి ఓజసా వా ఏతా వహంతీరివోద్గతీరివ ఆకూజతీరివ ధావంతీః ఓజ ఏవాస్యో ఉత్తరతో దధాతి తస్మాదుత్తరోర్ధ ఓజస్వితరః సంభార్యా గృహ్ణాతి తా మధ్య ఉపదధాతి ఇయం వై సంభార్యాః అస్యామేవ ప్రతిష్టతి పల్వల్యా గృహ్ణాతి తా ఉపరిష్టాదుపాదధాతి असो वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते
तदवरुन्धे तं वा एतमरुणाः केतवो वातरशना ऋषयो चिन्वन् तस्मादारुणकेतुकः तदेशाभ्यनु उक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतितिष्ठति य एतमग्निञ्चिनुते य उचैनमेवं वेद यानुदग्निमुत्तरवेदीं खात्वा अपां पूरयति अपागं सत्वत्वाय पुष्करपर्णगं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगं रुक्मः अमृतं पुरुषः एतावद्वा वा अस्ति यावदेतत् यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेव मेधमवरुन्धे अथो अस्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वा आह अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्च स्करर्धिया इति वायुवश्वारश्मिपतयः लोकं प्रणच्छिद्रं प्रण यास्तिस्रः परमजाः इन्द्रघोषा वो वसुभिरेवाह्येवेति पञ्चचितय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
नमो